उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। मुरारी त्रिगुणान्तकारी भानु सचिवो विशुतो बुधश्च गुरु च शुक्र शनि राहु केतु सर्वे ग्रह शान्तिकरा भवन्तु। हर्यां गौरी पद्मा शची मेधा सावित्री विजया जया देवसेन स्वाहा स्वाहा मातर लोकमातरा इष्टिपितदा कोटिरात्मन कुलदेवता गणेशेन पदेशेक षोडश हर्यां जज्ञे न दद्नामय दन्तदेवास्तानि धर्माणि प्रथमान्यासन्न ते अनकं महिमानः पूर्वे साध्याः सन्ति देवाः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। हरिः ॐ कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो दुर्गा प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रा प्रचोदयात्। सेवन्ति कामकुलजं भगवान् लब्धे पुण्या गजाभिकरवीललसालपुष्पे बिल्वा प्रभावित ओम पूर्वस्व श्रीपद श्री श्यामद शिवाय नमः। त्रिदलं त्रिगुणाकारं नेत्रं चतुरयायुधं त्रिजन्मव संहारं बिल्वपदं समर्पणं अखण्ड बिल्वपत्रे च पूजित शिवशङ्करं कोटिकन्या महादानं बिल्वपत्रं शिवार्पणं शान्ताकारं कुलशयनं पद्मनाभं सुरेशं विश्वाधारं गणसज्जं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलयनं योगिवृद्ध्यानगम्यं वन्दे विष्णुं भवरणं सर्वलोकैकनाथं। नानासुगन्धि पुष्पाणि यतकालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाण परमेश्वर। एक बार बोले श्री गणेश भगवान की जय। एक बार बोले सिद्धि विनायक गणेश भगवान की जय। एक बार बोले सूर्यादि नवग्रह देवता की जय।